इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको निक्षितः शास्त्री। आदौ मुख्य वार्ताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना प्रोक्तं यत् इदं आयव्यय संकल्प प्रपत्रं उद्योगेषु निवेश क्षेत्रेषु जनानां जीवनेषु च सकारात्मक परिवर्तनानि आनेष्यति। कृषकाः ग्रामाश्च सन्ति प्रपत्रस्य केन्द्रबिन्द्। आयव्यय संकल्प प्रपत्रे रक्षा परिव्यये 7.5% वृद्धिं कृत्वा आधुनिकीकरण क्षेत्रे ऐतिहासिको निर्णयो विहितः। ओमान देशेन भारतस्य कोरोना प्रतिरोधी सूच्यौषध प्रेषणाय आभारः प्रकटितः। प्रोक्तं च यत् अयं प्रकल्पः अस्माकं सर्वकारयोः जनानां च मध्ये सम्बन्धान् सुदृढीकरिष्यति। अपि च संयुक्तराष्ट्र सुरक्षा परिषद अद्य म्यांमारे सैन्यद्वारा विहितं सत्ता परिवर्तनम् अभिलक्ष्य चर्चां विधास्यति। प्रियाः श्रोतारः, कोरोना महामार्याः विरुद्धं देशः ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभि सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिकदौर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। प्रधानमन्त्रिणा नरेन्द्रमोदिना प्रोक्तं यत् आयव्यय संकल्प प्रपत्रं जनानां जीवनेषु सकारात्मक परिवर्तनानि आनेष्यति। तेनोक्तं यत् आयव्यय संकल्प पत्रं उद्योगक्षेत्रे निवेश क्षेत्रे अपि च आधारभूत क्षेत्रेषु नैकानि परिवर्तनानि विधास्यति। सममेव श्रीमोदिना प्रोक्तं यत् इदं प्रपत्रं ऐतिहासिकम् अपि च आत्मनिर्भरतायाः स्वप्नस्य साकाररूपेण अपि द्रष्टुं शक्यते। श्रीमान मोदी वित्त संकल्प प्रपत्रस्य महत्वं प्रतिपादयता उक्तवान् यत् युवभ्यः वृत्तेः नैकेषाम् अवसराणां, महिलानां जीवन सरलीकरणाय च स्थानं प्रदास्यति। दशकस्यास्य आधारभूतं भविष्यति इदं वित्त संकल्प पत्रम्। आयव्यय संकल्प प्रपत्रे रक्षा परिव्यये 7.5% वृद्धिं कृत्वा आधुनिकीकरण क्षेत्रे ऐतिहासिको निर्णयो विहितः। मूलराशेः परिव्यये वृद्धिः सायुध सैन्यानाम् आधुनिकीकरणाय ऐतिहासिकी। गत 15 वर्षेषु इयं सर्वतोऽधिका वृद्धिः अस्ति मूल परिव्यये। गृहमन्त्री अमितशाहः प्रावोचत् यत् आयव्यय पत्रम् इदम् आत्मनिर्भर भारतम् इत्युद्घोषं 30+ भारतीयानां च आत्मविश्वासस्य कौशलीय क्षमतायाश्च प्रकटीकरणं विद्यते। अवधेयं यत् वित्तमन्त्री श्रीमती निर्मला सीतारमणः ह्यः केन्द्रीय आय व्यय प्रपूरक संकल्प पत्रं संसदि प्रस्तुतवती। वित्तमन्त्रिणा आत्मनिर्भर भारतस्य लक्ष्यम् उद्दिश्य संकल्प पत्रम् इदं प्रस्तुतम्। ओमान देशेन भारतस्य कोरोना प्रतिरोधी सूच्यौषध प्रेषणाय आभारः प्रकटितः। प्रोक्तं च यत् अयं प्रकल्पः सर्वकारयोः जनानां च मध्ये सम्बन्धान् सुदृढीकरिष्यति। भारतद्वारा प्रेषितानि सूच्यौषधानि शनिवासरे मस्कटं प्राप्तानि। विदेशमन्त्री एस जयशंकरः प्रावोचत् यत् भारतेन ओमानं प्रेषितानि सूच्यौषधानि मित्रतायाः संवाहकानि सन्ति। संयुक्तराष्ट्र सुरक्षा परिषदः अध्यक्षराष्ट्रेण ब्रिटेन देशद्वारा प्रोक्तं यत् इदं म्यांमारे सैन्यद्वारा विहितं सत्ता परिवर्तनम् अभिलक्ष्य चर्चां कर्तुं वाञ्छति। सुरक्षा परिषद अद्य म्यांमारे परिस्थितिम् उद्दिश्य चर्चां विधास्यति। अवधेयास्पदं विद्यते यत् परिवेशी म्यांमार राष्ट्रे बलात् सैन्यशासनं जातम्। प्राक्तना राष्ट्रप्रमुखा च आंग सान सूची वर्या च सैनिकैः निगृहीता। देशस्य वार्षिक आय व्यय संकल्प पत्रमुद्दिश्य विभिन्नैः नेतृभिः स्वमतं प्रकटितम्। इति वार्ताः।